ऋणमोचन नृसिंहस्तोत्रम् ध्यानम् वागीशायस्य वदने लक्ष्मीर्यस्य च वक्ष्यसि यस्यास्ते हृदये संवितं नृसिंहमहं भजे अथस्तोत्रम् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीरुसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीरुसिंहं महावीरं नमामि ऋणमुक्त ये आन्त्रमालाधरं शङ्खशक्राब्दायुधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात्सर्वपापज्ञं कद्रुजविषणाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहानादेन महता दिग्विदिग्भयनाशनम् श्री महावीरं नमामि ऋणमुक्तये प्रह्लादवरदश्रीशं दैत्येश्वरविदारणं श्रीरुसिंहं महावीरं नमामि ऋणमुक्तये क्रूराग्रहैः पीडितानां भक्तानामभयप्रदं श्रीरुसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये इतं यः पठते नित्यं ऋणमोचन अनृणो जायते शीघ्रम् धनं विपुलमाप्नुयात् सर्वसिद्धिप्रदं ऋणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन स्तोत्रमिदं सः, इति श्रीरुसिंहपुराणे ऋणमोचन श्रीरुसिंहस्तोत्रं सम्पूर्णम्